त्रिंशदशकं दशकं 30 वामन अवतारः। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे सह तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशात् अदितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहामचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेः अमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पटुतमं वटुरूपमाधाः तावत् प्रजापतिमुखैः उपनीयमौञ्जिदण्ड अजिनाक्षवलयाधिभिरर्च्यमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्थम् इवादधानः दण्डं च दानवजनेषु इव सन्निधातुम् तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषी त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनो सनत्कुमारः योगीनु कोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोऽयम् अन्वधृत मूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतो नु तदिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेथाः। ॐ श्री हरे नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।